सुप्रभातं मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सुधर्मां श्रोतुं साम्प्रतं सुधर्मा श्रूयन्ताम्। मोदिना विश्व निवेशक शृंग सम्मेलनोद्घाटनं हैदराबाद। प्रधानमंत्री श्री नरेंद्र मोदी अष्टमे दिनांके वन अनुसंधान संस्थानम FRI इति अत्र द्विदिवसीय उत्तराखंड विश्व निवेशक सम्मेलनस्य शुभारम्भम् अकरोत्। उत्तराखंडे धननिवेशनेन राज्यं नूतनकेन्द्रं भूत्वा रूपितं भविष्यति। उत्तराखंडे मार्गः रैल् विमानक्षेत्रे अधिकवेगेन विकासेन प्रवासोद्यमस्य अभिवृद्धिः भविष्यति। स्वदेशे विवाहकार्यक्रमायोजनं कुर्वन्तु न तु परदेशे। उत्तराखण्डे गम्यस्थान विवाहकार्यक्रमस्य योजनां स्थापयितुम् आग्रहम् अकरोत्। भारतं तृतीयार्थव्यवस्थायां प्रकाश्यते। श्रोतारः अग्रे सरामः। मोदी इति आह्वयन्तु नवदले विश्वस्य जनप्रियेषु प्रभावशालीषु च नायकेषु अग्रगण्यः अस्ति भारतस्य प्रधानी नरेन्द्र मोदी। तस्य सन्ति अगाध संख्याकाः अभिमानिनः। तेषु भारतीय जनता पक्षस्य नायकैः कार्यकर्तृभिश्च सह अन्ये सामान्य नागरिकाः अपि सन्ति। सामाजिक माध्यमेषु अपि मोदी सक्रियः। तत्रापि अपार परिमाणे अनुयायिनः वर्तन्ते। सर्वे अभिमानिनः मोदीम् उद्दिश्य सादरं हे मोदी वर्य आदरणीयः मोदी इति आदि प्रकारेण आह्वयन्ति। परं नरेन्द्र मोदी तु माम् एवं प्रकारेण न आकारयन्तु। केवलं मोदी इति अनेन आह्वानेन अलम्। मम नाम केवलं मोदी इति मम नाम्नः पुरतः पृष्ठतः वा आदरणीय मोदी जी इति विशेषणयोजनेन अहं त्रपाम् अनुभवामि। जनानां यथा अर्थं भवति तथा तेषां भाषया संवहनं कुर्वन्तु। मम देशस्य च मध्ये अन्तरं वर्धयन्ति। यथा मोदेः प्रतिभूत्वं न तु मोदी जी प्रतिभूत्वया तानि विशेषणानि अतः तथा मा आह्वयन्तु इति व्यज्ञापयत्। भारतीय जनता पक्षस्य संसदीय सभायां भाषमाणः मोदी मम दृष्ट्या दीनाः युवकाः महिलाः कृषकश्चेति चतस्रः जातयः तेषाम् अभ्युदयाय भारतीय जनता पक्षस्य सर्वे नायकाः परिश्रमं कुर्युः वायकाः परिश्रमं कुर्युः। केन्द्र सर्वकारस्य विविध योजनाः गरिष्ठ प्रमाणेन जनान् प्राप्तुं विकसित भारत संकल्प यात्रायां भागिनो भवेयुः इति अकथयत्। श्रोतारः अग्रे सरामः। अपायकारिणां निषेधः नवदेहली। अपायकारिणां शुनक प्रभेदानां पालनाय नागरिकेभ्यः अनुमतिदान विषये सर्वकारः मासत्रयाभ्यन्तरे निर्णयं स्वीकुर्यात् इति देहली नगरस्य उच्च न्यायालयः अवोचत्। पिट्बुल टेरियर्सादयः विदेशीयाः स्वजातयः सन्ति। ते अत्यन्तम् अपायकारिणः वर्तन्ते। बहवः नागरिकाः तज्जातीयान् शुनकान् पालयन्ति। ते नैकदेशेषु निषिद्धाः। अतः अपायकारिणां तेषां पालनम् अवरोद्धव्यम् इति विज्ञप्य अक्टोबर मासे एव न्यायालयं प्रति आवेदनपत्रं समर्पितम् अवर्तत। मुख्य न्यायमूर्तेः मनमोहन वर्यस्य नेतृत्वे न्यायपीठेन विचारणा अकारि। एतद्विषये क्रम स्वीकरणाय प्रशासनाय अधिकारिभ्यश्च सूचनापि न्यायपीठेन दत्ता। विचारणायाः अवसरे अपायकारिणां विदेशीय शुनकानां पालनस्य स्थाने बलिष्ठाः भारतीयाः श्वानः पालयितुं शक्याः। तेषां पालनाय उत्तेजनं देयम्। भारतीयाः श्वानः न केवलं पुष्टांगाः किन्तु भारतस्य वातावरणे सम्यक्तया जीवन्ति। ते अत्यन्तं विरलतया रोगग्रस्ताः भवन्ति। अस्माभिः स्थलीयाः विचाराः लक्ष्ये सर्वदा स्थापनीयाः। प्रशासनाधिकारिणः अमुं विचारम् आद्यतारूपेण स्वीकृत्य मासत्रयाभ्यन्तरे निर्णयं स्वीकुर्युः इति न्यायपीठं निरदिशत्। अमुं विषयम् उद्दिश्य सम्बद्धाः विभागाः सूचिताः समालोचनं कृत्वा निर्णयं स्वीक्रियते इति सर्वकारस्य परतः न्यायवादिनः अवदन्। श्रोतारः अग्रे सरामः।
पलाण्डुः सुलभो जातः। पलाण्डु मूल्यानाम् आधिक्येन जनाः शुश्रूनयनाः क्रीणन्ति स्म। सम्प्रति मूल्यम् अवनतम् एवं ग्राहकाः सन्तुष्टाः भविष्यन्ति, किन्तु उत्पादकाः कृषिवलाः चिन्ताग्रस्ताः। महाराष्ट्रे पलाण्डुत्पादनम् उत्कृष्टं प्रभुत्वं च सम्पन्नम् इति श्रूयते। कथमपि भवतु, पलाण्डुप्रियाः आनन्दन्तु। अग्रे सरामः। समुद्र प्लास्टिक निष्कासन योजना सुवर्ण विधान सौधम बेलगावी कर्नाटक राज्यस्य व्याप्तो विद्यमानेभ्यः समुद्रेभ्यः प्लास्टिक त्याज्यानां निष्कासनाय 40 कोटि रूप्यक व्ययस्य केशोर योजनायाः कार्यान्वयनाय राज्यस्तरीय समितेः विशेषोद्देशस्य वाहक रचनायै सचिव संपुट सभा निर्धारम् अकरोत्। गुरुवासरे सुवर्ण सौदे प्रवृत्तायां सभायाम् अस्यां सिंधु सागरे प्लास्टिक मालिन्यस्य रोधनाय विश्व वित्त सहाय्य रूपये केसेर योजनायै अनुमोदना प्राप्ता। पंचवर्षाणां योजनामेतां कार्ये अन्वयनाय उन्नतस्तरीया समितिः एसपीवी च रचिता। 40 कोटि व्यये विश्व वित्तकोशः 70% राज्य सर्वकारस्य 30% धनस्य विनियोगं करिष्यति। श्रोतारः अग्रे सरामः। भारत रशियायोः बान्धव्य दृढीकरणं मास्को। रशिया भारतयाः बान्धव्यं दृढीकर्तुं भारतस्य प्रधानी मोदी प्रतिभूत्वम् इति रशियाध्यक्ष व्लादिमीर पुतिन प्राशंसत्। सेंट पीटर्सबर्ग मध्ये प्रवृत्तायां मूलधननिवेशकानां सभायां भाषमाणः पुतिन भारत रशियायोः मध्यस्य सर्वसम्बन्धाः सर्वक्षेत्रेषु स्थिराः भूत्वा अभिवृद्धिं प्राप्नुवन्तः सन्ति इति वक्तुम् इच्छामि। प्रधानी मोदी नेत्रिका नीतिः तस्य प्रतिभूत्वम् इति अकथयत्। श्रोतारः अग्रे सरामः। नूतन मुख्यमन्त्रिणे अभिनन्दनं। नवदेहले तेलंगाना प्रान्तस्य मुख्यमन्त्री भूत्वा प्रमाण वचनं स्वीकृतवन्तं रेवंत रेड्डीं प्रधानी मोदी अभ्यनन्दत्। ट्वीट कृतवान्। प्रधानी तेलंगाणस्य मुख्यमन्त्री भूत्वा प्रमाण वचनं स्वीकृतवते रेड्डी रेवन्ताय अभिनन्दनानि। राज्यस्य प्रगतये नागरिकाणां कल्याणाय यथासाध्यं सहकारः केन्द्रप्रशासनेन प्रदास्यते इति अहम् आश्वासनं ददामि इति असूचयत्। श्रोतारः अग्रे सरामः। पश्चिम घट्टः नूतन वृत्त निरीक्षा। नवदेहली कर्नाटक राज्यं संयोज्य षड राज्यानां व्याप्तो विद्यमाने पश्चिम घट्ट प्रदेशे परिसर सूक्ष्म वलय घोषणायाः सम्बन्धे नूतनतया रचितायाः समितेः वृत्तस्य निरीक्षा क्रियमाणा वर्तते इति केन्द्र सर्वकारः राज्यसभां प्रति असूचयत्। माधव गाडगिल कस्तूरी रंगन समितयोः वृत्ताय आक्षेपः व्यक्तीकृत इति नूतन समितिः संरचिता। समित्या एतावता वृत्तं दातव्यम् आसीत्, परं समय विस्तरणम् अपृच्छत् इति वृत्तार्पणे विलम्बः सञ्जात इति परिसर विभागस्य सचिव भूपेन्द्र यादव असूचयत्। श्रोतारः अग्रे सरामः। जनमानसम् अजानात् प्रधानी। नवदेहली भारतस्य पूर्वतन प्रधानमन्त्रिण्याः अनन्तरं जनमानसं ज्ञातवान् प्रधानिना मोदिः इति पूर्वतनः राष्ट्रपतिः प्रणव मुखर्जी अवदत् इति तस्य पुत्री शर्मिष्ठा अवदत्। प्रणव मुखर्जिना लिखिता दिनचर्या पित्रा सह कृतं सम्भाषणं प्रणव माय फादर डॉट रिमेम्बर्स इति पुस्तके शर्मिष्ठा एतम् अंशं समयोजयत्। 2014 अक्टोबर 23 दिनांके प्रणव मुखर्जी दिनचर्यायाम् उल्लेखनम् अकरोत्। सैनिकैः सह प्रवाहे संलग्नैः सह दीपावली आचरणम् इति इंदिरा गांधी अवदत्। तत् सूक्ष्मत्वम् अन्यत्र न अपश्यम्। इदानीं मोदौ दृष्टवान् इति मुखर्जी लिखितवान्। मोदिना सह प्रणवस्य विषये एकः अध्यायः अत्र वर्तते। श्रोतारः अग्रे सरामः। धीवराः बद्धा कोलंबो श्रीलंका देशस्य जलसीम्नि मत्स्य ग्रहणं कृतम् इति ज्ञात्वा भारतस्य
एकविंशति धीवराः द्वीपराष्ट्रस्य नौकादलेन बद्धाः। अयं विचारः नौकादलेन एव अभानि। मन्नराको विलनाक्षयोः प्रदेशयोः समुद्रे भारतीय धीवराः बद्धाः, तेषां नौकाः वशीकृताः सन्ति। भारत श्रीलंका देशयोः बान्धव्ये मत्स्यग्रहणम् एव एकं प्रधानं बाधकम् अस्ति। अस्मिन् वत्सरे सपादशतं धीवराः बद्धाः इति नौकादलेन भणितिः दत्ता। श्रोतारः अग्रे सरामः। लश्कर उग्रयोः स्वत्ववशीकरणं। श्रीनगरं पञ्चदशोत्तर-द्विसहस्रतम वर्षस्य अगस्ट 5 दिनाङ्के जम्मू काश्मीरस्य उधमपुर मण्डलस्य नरसुग्रामे सीमभद्रतादलस्य कश्चन योधः मारितः आसीत्। एतं लश्कर ए तोयबा उग्रसङ्घटनस्य उग्रद्वयम् अमारयत्। एतयोः उग्रयोः स्थिरस्वत्वं राष्ट्रियान्वेषणा संस्था स्ववशं स्वीकरोत्। फयाज अहमद आइटू, फयाज खार, खुर्शीद अहमद भट्ट नामकौ उग्रौ इति अभिज्ञातम्। एतौ विरुध्य देशद्रोहस्य प्रकरणं पञ्जीकृतम् आसीत्। श्रोतारः अग्रे सरामः। रमेश नायकाय बिलियनेर कृषक प्रशस्ति। कुंदापुरम कर्णाटक कृषि कार्येण एव वार्षिकम् 1,00,00,000 व्यवहारं कुर्वन्तं रमेश नायकं प्रति बिलियनेर प्रशस्तिः स्वयं अगच्छत्। उडुपी मण्डलस्य कुंदापुर मण्डलस्य तेकेटे ग्रामीणः प्रगतिशीलः कृषकः क्षीरोत्पन्नोद्यमी रमेश नायकः केन्द्र सर्वकारेण दीयमानां प्रशस्तिं प्राप्नोति। गुरुवासरे नवदेहल्यां त्रयोदश प्रहल भूवि कृषि कार्यं कुर्वन् अस्ति। 11 विविध जातीनां पुनः 1.634 इति विविध संक्रांतानां फलवृक्षान् आरोप्य नैसर्गिक कृषि द्वारा उत्तम फलानि वर्धयन् अस्ति। प्रचलिते कार्यक्रमे रमेशः भारत प्रधानिना बिलियनर कृषक प्रशस्तिं प्राप्नोत्। प्रगतिशीलः कृषकः उद्यमी च नायकोऽयं विविधे कृषिकार्ये आत्मानं न्ययोजयत्। केदूरु ग्रामस्य त्रयोदश प्रहल भूवि कृषि कार्यं कुर्वन् अस्ति। 11 विविध जातीनां विविध संक्रांतानां फलवृक्षान् आरोप्य नैसर्गिक कृषि द्वारा उत्तम फलानि वर्धयन् अस्ति। 63,000 अनानस फलसस्यानां संकलनम् अकरोत्। वृक्षद्वयस्य मध्ये मधुकर्कटीम् आन्तरसस्यानां रूपेण वर्धयत्। तेषां मध्ये 85,200 इति पनस वृक्षान् 50 ड्रागन फल वृक्षान् संयोज्य आहत्य 34,1600 विविध जातीय फल वृक्षान् आरोपयत्। जलाकर्षक गर्तान् निर्माय अंतर्जलस्य वर्धने कारणं सज्जातः कृषियासः क्षीरोत्पन्नोद्यमं कुर्वन् एषः तेक्कटे ग्रामे तण्डुल निर्माण कार्यगारम् अपि चालयति। श्रोतारः अग्रे सरामः। नासायाम् अक्षतया साधना। नवदेहली अमेरिका राष्ट्रस्य वैमानिक बाह्याकाश संशोधना संस्थायाम् उद्योगिनी भारत मूलीया अक्षता कृष्णामूर्ते मंगल ग्रहे रोवर नियंत्रणं कृतवती। आद्या भारतीय प्रजा इति गरिमाणं प्राप्नोत्। बाह्याकाश विज्ञानिनी अक्षता मंगल ग्रहात् न्यादर्शं भुवम् आनेतुं प्रयत्नरता। भारतेन सह समग्रं जगत् तस्याः साधनाम् अभ्यनन्दत्। अक्षता मैसाचुसेट्स तांत्रिक केन्द्रात् एरोनॉटिक्स एस्ट्रोनॉटिक्स मध्ये PhD पदवीम् अध्यगच्छत्। पूर्ण समयस्य अवकाशाय नासां प्रविष्टवती। एषा भारतीयेषु अन्यतमा। एषा प्रधान संशोधना अधिकारिणी विज्ञान योजना स्तरस्य नायिका च वर्तते। श्रोतारः अग्रे सरामः। मित्र पक्षाः उद्वतात् कांग्रेस पक्षात् दूरं गताः INDIS इति आख्यस्य पक्षसमूहस्य एकाधिकरण्यं यन्तं कालं न साधितम् इति प्रतिभाति। राजस्थान छत्तीसगढ़ मध्य प्रदेशेषु मोदी वात्या तरसा प्रावहत्। अपि च चातुर्या जिगीषुं कांग्रेस पक्षं न्यपातयत्। भग्न मनोरथम् अकरोत् च तेन प्रतीक्षितो नासेत् पराभव एषः। अत्रान्तरे कांग्रेस पक्षस्य औद्धत्यं मित्रपक्षे एव न असह्यत। अतएव
उक्तस्य पक्षसमूहस्य एकाधिकरण्यमेव न साधितमिति ब्रूमः। डिसेम्बरस्य षष्ठे दिने सम्पन्ने सभायां केचिन् मित्रपक्षाः अनुपस्थिताः कांग्रेस पक्षं विरुध्य तेषाम् असन्तोषः प्रकटितः। ममता अरविन्द अखिलेश प्रभृतयः कांग्रेस पक्षस्य आज्ञानुगामिनो भवितुं नेच्छन्ति। प्रतिपक्षाणां मैत्री राष्ट्रीयस्तरे सम्पन्नाः न तु राज्यस्तरे विधानसभा निर्वाचनेषु इति कांग्रेस पक्षस्य वादो मित्रपक्षेभ्यो न रोचते। सर्वे मित्रपक्षाः स्वस्वराज्ये स्वाधिकारम् इच्छन्ति। उक्तेषु त्रिषु राज्येषु यः पराभवो भवत् स तु कांग्रेस पक्षस्य एव न तु मित्रपक्षाणाम् इति तेषां वादः श्रोतव्य एव। मित्रपक्षाः सम्भूय गमिष्यन्ति चेत् जेष्यन्ति एव इति तेषाम् अभिप्रायः। मोदी विरोधिनः अस्वीकारार्थकतां त्यजन्तु शैव तान् जापयति इति लाभगणितं स्खलत्येव। भारतहिताय यत् इष्यते तदेव कृत्वा धन्यमन्या भवन्तु इति निवेदयामः। श्रोतारः अग्रे सरामः। अद्यतनीया वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनववार्ताभिः सह। श्वः तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतम्।